जय जिनेन्द्र। सकलारत चैतवंदन। सकलारत प्रतिष्ठानमधिष्ठानं शिवश्रियं भूभुवस्वस्त्रीयशानमाहरन्त्यं प्रणिद्यमहे नामाकृति द्रव्यभावे पुनतस्त्रीजगतजनं क्षेत्रे काले च सर्वस्त्रीनं हरतं समुपास्महे। आदिमं पृथ्वीनाथम् आदिमं निष्परिग्रहम् आदिमं तीर्थनाथं च ऋषभस्वामिनं स्तुमः। अर्हत्मन्तजितं विश्वकमलाकरभास्करम् अम्लान केवलादर्श संक्रांत जगतां स्तुवे। विश्वभव्यजनारामकुल्यातुल्या जयन्तितः देशनसमये वाचः श्रीसम्भव जगत्पतेः अनेकान्तमतान्मोभिः समुल्लासनचन्द्रमः दद्यादमन्द्रमानन्दं भगवानभिनन्दनः। द्युतस्किट किरीटशाणाग्रोन्ते जित्ताङ्घ्रि न खावलिः भगवान् सुमति स्वामीं तन्नोत्व भीमतानि वाम पद्मप्रह प्रभोर्दयः भास पुष्पन्तु वः श्रियम् अन्तरङ्गारि मथने कोपाटोपादिवारुणः श्रीसुपार्श्वजिनेन्द्राय महेन्द्र महिताङ्ग्रहे नमश्चतुर्वर्णसङ्ग गगनाभोगभास्वते चन्द्रप्रभ प्रभोश्चन्द्र मरीचीन चयोज्ज्वला मूर्तिमूर्तसिद्ध्य ध्यान निर्मितेव श्रियेस्तु वः करामकलवद विश्वं कलयन केवली श्रिया अचिन्त्य महात्म्यनिधिः सुविधिर्बोधयेस्तु वः सत्त्वानां परमानन्द कन्दोन्द भेदन वाम्बुदः स्वादादामृत निश्चन्दी शीतलः पातु वोजिनः भवरोगान्तर्जन्तूनां मगधं कारदर्शनः निःश्रेय श्रीरमणः श्रेयांसः श्रेयस्तु वः विश्वोपकारकीभूत तीर्थकृत कर्म निर्मितिः सुरासुरनरैः पूज्यो वासपूज्यः पुनातुः विमलस्वामिनो वाचः कतकक्षोदरः जयन्ति त्रिजगच्चेतो जलन्नैर्मल्य हेतर्वः स्वयंभूरमणस्पर्धी करुणारसवारिणाम् अनन्तजिदनन्तः वा प्रयश्चन्तु सुखश्रियं कल्पद्रुमसधर्माणामिष्टप्राप्तो शरीरिणां चतुर्धां धर्मदेष्टारं धर्मनाथमुमास्महे सुधासोदर वाग्ज्योत्स्ना निर्मलीकृतदिङ्मुखः मृगलक्ष्म्यातमः शान्तेः शान्तिनाथजिनोस्तुवः श्रीकुन्थुनाथो भगवान् सनाथोऽतिशयद्विभिः सुरासुरनृनाथानामेकनाथोऽस्तुव श्रीः अरनाथस्तु भगवान् चतुर्थारन भोरविः चतुर्थ पुरुषार्थ श्रीविलासंवितो नोतु वः सुरासुरनराधीश मयूरनववारिदं कर्मधृन्नुल्मले हस्ति मल्लं मल्लिमभिष्टुमः जगन्महामोहनिद्रा प्रत्यूष समयोपमं मुनिसुव्रतनाथस्य देशनावचनं स्तुमः लुठन्तो नमतां मूर्धिं निर्मलीकारकारणं वारिप्लवा इव नमेः पान्दुपादनखा शवः यदुवंशसमुद्रेन्दुः कर्मकक्षहुताशनः अरिष्टनेमिर्भगवान् भूयादवोरिष्टनाशनः कमठे धर्णेन्द्रे च स्वोचितं कर्म कुर्वन्ति प्रभुस्तुल्यमनोवृत्तिः पार्श्वनाथः श्रीयस्तुवः श्रीमते वीरनाथाय सनाथाय दबुधश्रिया महानन्दसरोराजमरालाय हन्ते नमः कृतापराधेऽपि जने कृपा मन्थरतारयोः ईषद्बाष्पाद्योर्भद्रः श्रीवीरजिननेत्रयोः जयति विजितान्यतेजः सुरासुराधीशसेवितः श्रीमान् विमलस्त्रासविरहितस्त्रीभुवनचूडामणिर्भगवान् वीर सर्वसुरासुरेन्द्रमहितो वीरं बुधा संशितः वीरेणाभिरस्वकर्मनिचयो वीराय नित्य नमः वीरातीतमितं प्रवृतमतुलं वीरस्य घोरं तपो वीरे श्रीधृतिकीर्तिकान्तिनिचयः श्रीवीरभद्रं दिशः अवनीनतलगानां कृत्रिमानां वरभुवनगतानां दिव्यवैमानिकानाम् इह मनुजकृतानां देवराजाचितानां जिनवरभुवनानां भावतोह नमामि सर्वेषां वेदसामाद्यमादिमं परमेष्टिनां देवादिदेवं सर्वज्ञं श्रीवीरं प्रणिदध्यमहे देवोनेकभवोर्जितर्जितमहापापप्रदीपानलो देवसिद्धिवधू विशालहृदयालङ्काराहारोपमः देवोष्ठादशदोषसिन्धुरघटा निर्वेदपञ्चाननो भव्यानां विदधातु वाञ्छितफलं श्रीवीतरागोजिनः ख्यातोष्टापदपर्वतो गजपदः समेतशैलाभिदः श्रीमान् रैवतकः प्रसिद्धमहिमा शत्रुञ्जयो मण्डपः
वैभारः कनकाचलोर्बुदर्गैः श्रीचित्रकूटादयस्त्रत श्रीऋषभादयो जिनवरा कुर्वन्तु वो मङ्गलम् कुर्वन्तु वो मङ्गलम्